यदीम नारायणात् प्राणो जायते मनःसर्वेन्द्रियाणि च खम्बाजुर्ज्योतिराम पृथिवी विश्वस्य धारिणी नारायणात् ब्रह्मा जायते नारायणात् रुद्रो जायते नारायणादिन्द्रो जायते नारायणात् प्रजापतयः प्रजायन्ते नारायणाद्वादशादित्या रुद्रावसवः सर्वाणि च छन्दागुंसि नारायणादेव समुत्पद्यन्ते नारायणे प्रवर्तन्ते नारायणे प्रलीयन्ते ॐ अथनित्यो नारायणः ब्रह्मा नारायणः शिवश्च नारायणः शक्रश्च नारायणः कालश्च नारायणः दिशश्च नारायणः विदिशश्च नारायणः ऊर्ध्वश्च नारायणः अधश्च नारायणः अङ्गम् एवं वेदा स विष्णुरेव भवति स विष्णुरेव भवति ओमित्यग्रे व्याहरेत् नम इति पश्चात् नारायणायेत्युपरिष्टात् ओमित्येकाक्षरम् नमः वै नारायणस्याष्टाक्षरम् पदमध्यैति अनवभ्रुवः सर्वमायुरेति विन्दवे प्राजावत्यम् राजस्पौषम् गौवत्यम् ततोऽमृतत्वमश्नुते ततोऽमृतत्वमश्नुत इति ताने कथा समुपरत्तते ततोमिति यमुक्त्वा उच्यते योगी जन्म संसारबन्धनात् ॐ नमो नारायणः पुरुषः सहस्राक्षः सहस्रवाद् स भूमिम् विश्वतो भृत्वा अत्यधिष्ठद्दशाङ्गुलम् पुरुष एवेदकम्